ॐ श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच, मय्यासक्तमनाः पार्थ योगैर्युञ्जन्मदाश्रयः। असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानन्तेऽहं सविज्ञानम् इदौ वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु। कश्चिद्यततिसिद्धये यततामपि सिद्धानां कश्चिन्मा वेति तत्त्वतः। भूमिरापो नलो वायुः, खं मनो बुद्धिरेव च अहङ्कार इतीयं मे। भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेदन्धार्यते जगत्, एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवप्रलयस्तथा मत्तः परतरं नान्यत्। किञ्चिदस्ति धनञ्जय, मयि सर्वमिदं प्रोतम्। सूत्रे मणिगणायिव रसोऽहमप्सु कौन्तेय। प्रभास्मि शशिसूर्ययोः, प्रणवः सर्ववेदेषु। शब्दःखे पौरुषन्दृषु, पुण्यो गन्धः पृथिव्यां च। तेजश्चास्मि विभावसौ, जीवनं सर्वभूतेषु। तपश्चास्मि तपस्विषु, बीजं मां सर्वभूतानां। विद्धि पार्थ सनातनं, बुद्धिर्बुद्धिमतामस्मि। तेजस्तेजस्विनामहं, बलं बलवताञ्चाहम्। कामरागविवर्जितं, धर्माविरुद्धोऽभूतेषु। कामोऽस्मि भरतर्षभ, ये चैव सात्विका भावाः। राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि। नद्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैः। येभिः सर्वमिदं जगत् मोहितन्नाभिजानाति। मामेभ्यः परमव्ययं, दैवी ह्येषा गुणमयी। मम मायादुरत्यया मामेव ये प्रपद्यन्ते। मायामेतान्तरन्ति ते, न मां दुष्कृतिनो मूढाः। प्रपद्यन्ते नराधमाः, माययापहृतज्ञानाः। आसुरं भावमाश्रिताः, चतुर्विधा भजन्ते मां। जना सुकृतिनोऽर्जुन, आर्तो जिज्ञासुरर्थार्थी। ज्ञानी च भरतर्षभ, तेषां ज्ञानी नित्ययुक्तः।
एक भक्तिर विशिष्यते प्रियो हि ज्ञानिनो त्यर्थम् अहम् स च मम प्रियः उदाराः सर्वे वैते ज्ञानी त्वात्मैव मे मतम् आस्थितस्त हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्तन्नियममास्थाय प्रकृत्या नियता स्वया यो यो यां तनु भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तौ व्यक्तिमापन्नम् मन्यन्ते माम बुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमम् नाहं प्रकाशस्य सर्वस्य योगमाया समावृतः मूढोऽयं जाप्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मान्तु वेदन कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहम् सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणाम् ते द्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढौ व्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः।